प्राचेव दिग्जनयति स्फुरदंशुजालम् स्त्रीणां शतानि शतशो जनयन्ति पुत्रान् नान्यासु तं त्वदुपमं जननी प्रसूता सर्वादिशो दधति भानि सहस्ररश्मिम् प्राचेव दिग्जनयति स्फुरदंशुजालम् स्त्रीणां शतानि शतशो जनयन्ति पुत्रान् नान्यासु तं त्वदुपमं जननी प्रसूता सर्वादिशो दधति भानि सहस्ररश्मिम् प्राचेव दिग्जनयति स्फुरदंशुजालम् स्त्रीणां शतानि शतशो जनयन्ति पुत्रान् नान्यासु तं त्वदुपमं जननी प्रसूता सर्वादिशो दधति भानि सहस्ररश्मिम् प्राचेव दिग्जनयति स्फुरदंशुजालम् स्त्रीणां शतानि शतशो जनयन्ति पुत्रान् नान्यासु तं त्वदुपमं जननी प्रसूता सर्वादिशो दधति भानि सहस्ररश्मिम् प्राचेव दिग्जनयति स्फुरदंशुजालम् स्त्रीणां शतानि शतशो जनयन्ति पुत्रान् नान्यासु तं त्वदुपमं जननी प्रसूता सर्वादिशो दधति भानि सहस्ररश्मिम् प्राचेव दिग्जनयति स्फुरदंशुजालम् स्त्रीणां शतानि शतशो जनयन्ति पुत्रान् नान्यासु तं त्वदुपमं जननी प्रसूता सर्वादिशो दधति भानि सहस्ररश्मिम् प्राचेव दिग्जनयति स्फुरदंशुजालम् स्त्रीणां शतानि शतशो जनयन्ति पुत्रान् नान्यासु तं त्वदुपमं जननी प्रसूता सर्वादिशो दधति भानि सहस्ररश्मिम् प्राचेव दिग्जनयति स्फुरदंशुजालम् स्त्रीणां शतानि शतशो जनयन्ति पुत्रान् नान्यासु तं त्वदुपमं जननी प्रसूता सर्वादिशो दधति भानि सहस्ररश्मिम् प्राचेव दिग्जनयति स्फुरदंशुजालम् स्त्रीणां शतानि शतशो जनयन्ति पुत्रान् नान्यासु तं त्वदुपमं जननी प्रसूता सर्वादिशो दधति भानि सहस्ररश्मिम् प्राचेव दिग्जनयति स्फुरदंशुजालम् स्त्रीणां शतानि शतशो जनयन्ति पुत्रान् नान्यासु तं त्वदुपमं जननी प्रसूता सर्वादिशो दधति भानि सहस्ररश्मिम् प्राचेव दिग्जनयति स्फुरदंशुजालम् स्त्रीणां शतानि शत
प्राच्येव दिग्जनयति स्फुरदंशुजालम् स्त्रीणां शतानि शतशो जनयन्ति पुत्रान् नान्यासु तं त्वदुपमं जननी प्रसूता सर्वादिशो दधति भानि सहस्ररश्मिम् प्राच्येव दिग्जनयति स्फुरदंशुजालम् स्त्रीणां शतानि शतशो जनयन्ति पुत्रान् नान्यासु तं त्वदुपमं जननी प्रसूता सर्वादिशो दधति भानि सहस्ररश्मिम् प्राच्येव दिग्जनयति स्फुरदंशुजालम् स्त्रीणां शतानि शतशो जनयन्ति पुत्रान् नान्यासु तं त्वदुपमं जननी प्रसूता सर्वादिशो दधति भानि सहस्ररश्मिम् प्राच्येव दिग्जनयति स्फुरदंशुजालम् स्त्रीणां शतानि शतशो जनयन्ति पुत्रान् नान्यासु तं त्वदुपमं जननी प्रसूता सर्वादिशो दधति भानि सहस्ररश्मिम् प्राच्येव दिग्जनयति स्फुरदंशुजालम् स्त्रीणां शतानि शतशो जनयन्ति पुत्रान् नान्यासु तं त्वदुपमं जननी प्रसूता सर्वादिशो दधति भानि सहस्ररश्मिम् प्राच्येव दिग्जनयति स्फुरदंशुजालम् स्त्रीणां शतानि शतशो जनयन्ति पुत्रान् नान्यासु तं त्वदुपमं जननी प्रसूता सर्वादिशो दधति भानि सहस्ररश्मिम् प्राच्येव दिग्जनयति स्फुरदंशुजालम् स्त्रीणां शतानि शतशो जनयन्ति पुत्रान् नान्यासु तं त्वदुपमं जननी प्रसूता सर्वादिशो दधति भानि सहस्ररश्मिम् प्राच्येव दिग्जनयति स्फुरदंशुजालम् स्त्रीणां शतानि शतशो जनयन्ति पुत्रान् नान्यासु तं त्वदुपमं जननी प्रसूता सर्वादिशो दधति भानि सहस्ररश्मिम् प्राच्ये